ॐ श्री गणेशाय नमः। श्री शिवाष्टोत्तरशतनाम स्तोत्रम् विनियोगः। अस्य श्री शिवाष्टोत्तरशत दिव्यनाम स्तोत्रमाला मन्त्रस्य नारायण ऋषिः, अनुष्टुप् छन्दः, श्री सदाशिवः परमात्मा देवता, गौरी उमा शक्तिः, श्री साम्ब सदाशिव प्रीत्यर्थे जपे विनियोगः। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्गलितविग्रहः श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोऽनघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रथमाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः मृजः पशुपतिः देवो महादेवो व्ययो हरिः पूषा दन्तविद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अवर्गप्रदोऽनन्तस्तारका परमेश्वरः। एतत् अष्टोत्तरं शतं नाम्ना शतनाम्नाय संमितां शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादताम् त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवाप सा शरीरार्धं प्रसादात् शूलपाणिनः। यस्त्रिसन्ध्यं पठेन्नित्यं नाम्ना अष्टोत्तरं शतं शतरुद्री त्रिरावृत्त्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदाम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः। अन्धकासुरसूदनः। गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः। भीमः परशुहस्तश्च मृगपाणिर्जटाधरः। कैलासवासी कवची कठोरस्त्रिपुरान्तकः। वृषाङ्को वृषभारूढो भस्मो दुलितविग्रहः। श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः। सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः। हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः। विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः। हिरण्यरेता दुर्धर्षः गिरीशो गिरीशो नघः। भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः। कृतिवासा पुरारातिर्भगवान् प्रथमाधिपः। मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः। व्योमकेशो महासेन जनकश्चारुविक्रमः। रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः। अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः। शाश्वतः खण्डपरशुरजः पाशविमोचकः। मृजः पशुपतिः देवो महादेवो व्ययो हरिः। पूषा दन्तविद्यग्रो दक्षाध्वरहरो हरः। भगनेत्रभिद्यक्तो सहस्राक्षः सहस्रपात्। अवर्गप्रदो अनन्तस्तारका परमेश्वरः। एतद् अष्टोत्तरं शतं नाम्ना शतनाम्नाय संहितां। शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां। त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः। अवाप सा शरीरार्धं प्रसादात् शूलपाणिनः। यस्त्रिसन्ध्यां पठे नित्यं नाम्ना अष्टोत्तरं शतं। शतरुद्रीतिरावृत्त्या यत्फलं लभते नरः। तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत्। बिल्वपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलैः। तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदाम्। अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः। वामदेवो विरूपाक्षः कपर्दी नीललोहितः। शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः। शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः। भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः। उग्रः कपाली कामारिरन्धकासुरसूदनः। गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः। भीमः परशुहस्तश्च मृगपाणिर्जटाधरः। कैलासवासी कवची कठोरस्त्रिपुरान्तकः। वृषाङ्को वृषभारूढो भस्मो दुलितविग्रहः। श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः। सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः। हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः। विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः। हिरण्यरेता दुर्धर्षः गिरीशो गिरीशो नघः। भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः। कृतिवासा पुरारातिर्भगवान् प्रथमाधिपः। मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः। व्योमकेशो महासेन। जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुर्अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तेरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुर् अजः पाशविमोचकः मृजः पशुपतिः देवो महादेवो व्ययो हरिः पूषा दन्तविद्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्यक्तो सहस्राक्षः सहस्रपात् अवर्गप्रदो अनन्तस्तारका परमेश्वरः। एतद् अष्टोत्तरं शतं नाम्ना शतनाम्नाय संहितां शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवाप सा शरीरार्धं प्रसादात् शूलपाणिनः। यस्त्रिसन्ध्यां पठे नित्यं नाम्ना अष्टोत्तरं शतं शतरुद्रीतिरावृत्त्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदाम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मो दुलितविग्रहः श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोऽनघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृतिवासा पुरारातिर्भगवान् प्रथमाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुर्अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तेरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुर् अजः पाशविमोचकः मृजः पशुपतिः देवो महादेवो व्ययो हरिः पूषा दन्तविद्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्यक्तो सहस्राक्षः सहस्रपात् अवर्गप्रदो अनन्तस्तारका परमेश्वरः। एतद् अष्टोत्तरं शतं नाम्ना शतनाम्नाय संहितां शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवाप सा शरीरार्धं प्रसादात् शूलपाणिनः। यस्त्रिसन्ध्यां पठे नित्यं नाम्ना अष्टोत्तरं शतं शतरुद्रीतिरावृत्त्या। यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत्। बिलपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मो दुलितविग्रहः श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोऽनघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रथमाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः मृजः पशुपतिः देवो महादेवो व्ययो हरिः पूषा दन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अवर्गप्रदोऽनन्तस्तारका परमेश्वरः। एतदष्टोत्तरं शतं नाम्ना शतनाम्नाय संहितां शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादात् शूलपाणिनः यस्त्रिसन्ध्यां पठे नित्यं नाम्ना अष्टोत्तरं शतं शतरुद्रीतिरावृत्त्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत्। बिलपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः। गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मो दुलितविग्रहः श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृतिवासा पुरारातिर्भगवान् प्रथमाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुर्अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुर् पाशविमोचकः मृजः पशुपतिः देवो महादेवो व्ययो हरिः पूषा दन्तविद्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अवर्गप्रदोऽनन्तस्तारका परमेश्वरः। एतद् अष्टोत्तरं शतं नाम्ना शतनाम्नाय संहितां शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवाप सा शरीरार्धं प्रसादात् शूलपाणिनः। यस्त्रिसन्ध्यां पठे नित्यं नाम्ना अष्टोत्तरं शतं शतरुद्रीतिरावृत्त्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलै तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदाम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभा शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मो दुलितविग्रहः श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृतिवासा पुरारातिर्भगवान् प्रथमाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः। रुद्रो भूतपतिः स्थाणुर्अहिर्बुध्न्यो दिगम्बरः। अष्टमूर्तेरनेकात्मा सात्विकः शुद्धविग्रहः। शाश्वतः खण्डपरशुरजापाशा विमोचकः। मृजः पशुपतिः देवो महादेवो व्ययो हरिः। पूषा दन्तविद्यग्रो दक्षाध्वरहरो हरः। भगनेत्रभिद्यक्तो सहस्राक्षः सहस्रपात्। अवर्गप्रदोऽनन्तस्तारका परमेश्वरः। एतदष्टोत्तरं शतं नाम्ना शतनाम्नाय संहितां। शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां। त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः। अवापसा शरीरार्धं प्रसादात् शूलपाणिनः। यस्त्रिसन्ध्यां पठे नित्यां नाम्ना अष्टोत्तरं शतं। शतरुद्रीतिरावृत्त्या यत्फलं लभते नरः। तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत्। बिलपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलैः। तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदाम्। अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः। वामदेवो विरूपाक्षः कपर्दी नीललोहितः। शङ्करः शूलपाणिश्च खड्वाङ्गी विष्णुवल्लभः। शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः। भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः। उग्रः कपाली कामारिरन्धकासुरसूदनः। गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः। भीमः परशुहस्तश्च मृगपाणिर्जटाधरः। कैलासवासी कवची कठोरस्त्रिपुरान्तकः। वृषाङ्को वृषभारूढो भस्मो दुलितविग्रहः। सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः। सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः। हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः। विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः। हिरण्यरेता दुर्धर्षः गिरीशो गिरीशो नघः। भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः। कृतिवासा पुरारातिर्भगवान् प्रथमाधिपः। मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः। व्योमकेशो महासेन जनकश्चारुविक्रमः। रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः। अष्टमूर्तेरनेकात्मा सात्विकः शुद्धविग्रहः। शाश्वतः खण्डपरशुरजापाशा विमोचकः। मृजः पशुपतिः देवो महादेवो व्ययो हरिः। पूषा दन्तविद्यग्रो दक्षाध्वरहरो हरः। भगनेत्रभिद्यक्तो सहस्राक्षः सहस्रपात्। अवर्गप्रदोऽनन्तस्तारका परमेश्वरः। एतदष्टोत्तरं शतं नाम्ना शतनाम्नाय संहितां। शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां। त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः। अवापसा शरीरार्धं प्रसादात् शूलपाणिनः। यस्त्रिसन्ध्यां पठे नित्यां नाम्ना अष्टोत्तरं शतं। शतरुद्रीतिरावृत्त्या यत्फलं लभते नरः। तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत्। बिलपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खड्वाङ्गी विष्णुवल्लभः शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्दुलितविग्रहः श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोऽनघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृतिवासा पुरारातिर्भगवान् प्रथमाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः मृजः पशुपतिः देवो महादेवो व्ययो हरिः पूषा दन्तविद्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अवर्गप्रदोऽनन्तस्तारका परमेश्वरः। एतदष्टोत्तरं शतं नाम्ना शतनाम्नाय संमितां शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापशा शरीरार्धं प्रसादात् शूलपाणिनः यस्त्रिसन्ध्यां पठे नित्यं नाम्ना अष्टोत्तरं शतं शतरुद्रीतिरावृत्त्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत्। बिलपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खड्वाङ्गी विष्णुवल्लभः शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः। कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मो दुलितविग्रहः श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृतिवासा पुरारातिर्भगवान् प्रथमाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तेरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुर् अजः पाशाविमोचकः मृजः पशुपतिः देवो महादेवो व्ययो हरिः पूषा दन्तविद्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्यक्तो सहस्राक्षः सहस्रपात् अवर्गप्रदोऽनन्तस्तारका परमेश्वरः। एतत् अष्टोत्तरं शतं नाम्ना शतनाम्नाय संहितां शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादात् शूलपाणिनः यस्त्रिसन्ध्यां पठे नित्यां नाम्ना अष्टोत्तरं शतं शतरुद्रीत्रिरावृत्त्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलै तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदाम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खड्वाङ्गी विष्णुवल्लभः शिवविष्णु अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मो दुलितविग्रहः श्यामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृतिवासा पुरारातिर्भगवान् प्रथमाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुर्। अहिर्बुध्न्यो दिगम्बरः। अष्टमूर्तेरनेकात्मा सात्विकः शुद्धविग्रहः। शाश्वतः खण्डपरशुरजः पाशविमोचकः। मृजः पशुपतिः देवो महादेवो व्ययो हरिः। पूषा दन्तविद्यग्रो दक्षाध्वरहरो हरः। भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात्। अवर्गप्रदोऽन्तस्तारका परमेश्वरः। एतदष्टोत्तरं शतं नाम्ना शतनाम्नाय संहितां। शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादतां। त्रैलोक्यमन्वहं देवी वर्षमेकं प्रयत्नतः। अवापसा शरीरार्धं प्रसादात् शूलपाणिनः। यस्त्रिसन्ध्यां पठे नित्यां नाम्ना अष्टोत्तरं शतं। शतरुद्रीतिरावृत्त्या यत्फलं लभते नरः। तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वा नामभिः पूज्य कुलकोटिं समुद्धरेत्। बिल्वपत्रे प्रशस्तैश्च पुष्पैश्च तुलसीदलैः। तिलाक्षतैर्यजेद्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपतिरेकमेवापवर्गदाम्। अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते।